श्री गंगानारायण देवाष्टकम् कुलस्थितान् कर्मिण उद्दिदीर्षोर् गंगैव यस्मिन् कृपया विशेष श्रीचक्रवर्ती दयतां स गंगा नारायणः प्रेमरसाम्बुधिर्मां नरोत्तमो भक्त्यवतार एव यस्मिन् स्वभक्तिं निददौ मुदैव श्रीचक्रवर्तीं दयतां स गंगा नारायणः प्रेमरसाम्बुधिर्मां वृन्दावने यस्य यशः प्रसिद्धम् अद्यापि गीयते सतां सदसु श्रीचक्रवर्ती दयतां स गंगा नारायणः प्रेमरसाम्बुधिर्मां श्रीगोविन्ददेवद्विद्वत्वशंसी श्रुतिं वदन् सद्दिपदं निरास्तात् श्रीचक्रवर्ती दयतां स गंगा नारायणः प्रेमरसाम्बुधिर्मां श्रीशौल्ययुक्तो गुणरत्नराशिः पण्डित्यसारः प्रतिभाविवस्वान् श्रीचक्रवर्ती दयतां स गंगा नारायणः प्रेमरसाम्बुधिर्मां जनान् कृपादुष्टिभिरेव सद्यः प्रपद्यमानान् स्वपदेकरोद्यः श्रीचक्रवर्ती दयतां स गंगा नारायणः प्रेमरसाम्बुधिर्मां लोके प्रभुत्वं स्थिरभक्तियोगं यस्मै स्वयं गौर हरिर्व्यतानीत् श्रीचक्रवर्ती दयतां स गंगा नारायणः प्रेमरसाम्बुधिर्मां बृन्दावनीयातिरहस्य भक्तेर्ज्ञानं विना यः न कृतोऽपि सिद्ध्येत् श्रीचक्रवर्ती दयतां स गंगा नारायणः प्रेमरसाम्बुधिर्मां विश्वं भवान् यश्चरणेषु गंगा नारायण प्रेमाम्बुराशेः ये तत्पठेत् अष्टकमेकचित्तः स तत्परिवारपदं प्रयाति इति श्रीमद्वत् विश्वनाथचक्रवर्ती विरचितं श्री गंगानारायण देवाष्टकं सम्पूर्णम्।